नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। तत्र गतचर्चायां सुरेशः इति विषये चर्चितमासीत्। सुरेशः, द नेम् सुरेशा, सुराणाम् ईशः सुरेशः। सुराः इत्युक्ते सुरान्ति इति सुराः। सु इत्युक्ते गुड्, सु रान्ति, रान्ति मीन्स् ब्रिङ्गिङ्ग्, सुरान्ति इति सुराः। ये जना देवाः इत्यर्थः, देवाः डेटीस्, सुरान्ति सुराः इति। तर्हि सुरेशः इत्युक्ते ये उत्तमं स्वीकृत्य आगच्छन्ति ते सुराः, तेषामपि ईश्वरः इत्युक्ते हिंदी भाषायां वक्तव्यं चेत् जो अच्छे अच्छों को ले आने वाले, यथा वृष्टिः इत्येतत् रान्ति, वृष्टिः तु इत्येतत् मङ्गलम् अस्ति, सु अस्ति, सु अस्तु अस्ति, अथवा सुघटना अस्ति। वृष्टिः भवति चेत् सा घटना सुघटना भवति। वृष्टिः भवति चेत् सुपुष्पं विकसति। वृष्टिः भवति चेत् सुफलं भवति, सुफलं प्राप्यते। सुफलम् इत्युक्ते तदपि तत् सु रान्ति स्वीकृत्य आगच्छन्ति, ले आते हैं, एवम् अर्थः अस्ति। रा धातुः इत्युक्ते तत्र आनयति इत्यर्थः। ले आते हैं, दे ब्रिंग्स सु, उत्तमं रान्ति सुराः इत्युक्ते देवाः इत्यर्थः। तेषां देवतानामपि ईश्वरः सुरेशः इति अस्ति। तर्हि एतद्विषये अपि बहु किमपि चर्चितं। तर्हि सुराः इत्युक्ते सुष्टु कः राति, उत्तमं सुवस्तुं कः राति, कौन ले आता है, एवं इत्यादि प्रश्नः आसीत्। तत्र वयं चर्चितवन्तः। तत्र यत्किमपि शक्ति अस्ति मङ्गलं अस्माकं जीवने ददाति, ते सुराः इति उक्त्वा तेषामपि कार्यं कथं भवति, केन कारणेन, अथवा तेषामपि कारणं किमस्ति, अथवा कस्मात् एतत् सर्वं, एते शक्तयः कार्यं कुर्वन्ति, ये शक्ति किस कारण से कार्य करते हैं, तर्हि तेषामपि ईश्वरः अस्ति सुरेशः इति। परमशक्तिः यः अस्ति, सम्पूर्णजगतः नियन्त्रणं यत् करोति, एकं तदेकं सुरेशः इति नाम उक्तमासीत्। पुनः शरणम् इति नाम्नः विषये चर्चितमासीत्। शरणम् इस नाम के बारे में चर्चा क्रियते। तर्हि शृणाति दुःखम् अनेन इति शरणं। शृणाति इत्युक्ते नाशयति, द वन हू मेक तत्र नाश ऑफ ऑल दुःखास्, सर्वेषां दुःखानां नाशं करोति। शृणाति दुःखम् इति शरणं। शरणम् अहं बुद्धं शरणं गच्छामि इत्यत्र वयं पंक्ति मध्ये शरणम् इति शब्दं श्रुतवन्तः। ಈ ಶರಣಂ ಅನ್ನೋ ಶಬ್ದಗಳನ್ನು ಕೇಳಿದ್ದೀವಿ, एवं श्रुतम् आसीत्। अन्यत्र भवन्तः कुत्रापि शरणम् इति शब्दं श्रुतम् अस्ति वा, भवद्भिः श्रुतम् अस्ति वा, आप लोगों से कहीं सुना है? श्री कृष्ण शरणं मम एवं अस्ति। हाँ, श्री कृष्ण शरणं मम, कृष्ण ही मेरा शरण है। एवं पुनः शरणम् इत्युक्ते गतिः। आङ्ग्लभाषायां शरणम् इत्यस्य अनुवादं किमपि, अनुवादशब्दं किमपि अस्ति वा प्रसिद्धं? जानन्ति वा? आङ्ग्लभाषा सरेण्डर् इति वा शरणं? तत्र तद्विषये किमपि भवतु। शरणं समर्पणम् इत्युक्ते सरेण्डर्।
समर्पणं खलु ओ सरेण्डर् समर्पणम् इति अस्ति। शरण हम्म, शरणं न जानामि। इत्युक्ते अस्माकं बहुविध दुःखानि भवन्ति। उदाहरणार्थं हम्म, अ, किमपि रोगः अस्ति तर्हि रोगस्य शरणं कः अस्ति? वैद्यः शरणं भवति। रोग के शरण में कौन होता है? वैद्यः रोगस्य। पुनः कुत्रापि गन्तव्यमस्ति किन्तु बहु वेगेन गन्तव्यं तर्हि तस्य शरणं विमानयानम् अस्ति। एवमेव बहूनि दुःखानि सन्ति। दुःखनिवारणार्थं बहवः पदार्थाः भवन्ति। दुःखादिकं भवति। दुःखानां निवारणार्थं अ, बहु किमपि भवति। शरणं वयं गच्छामः। हम्म। तर्हि तथापि किमपि दुःखं भवत्येव खलु। हम्म। यत् किमपि दुःखमस्ति तस्य निवारणार्थम् अन्यस्य शरणं गच्छामः। अ, अ, निरन्तरं सर्वत्र वयं प्रयासं कुर्मः। यथा भोजनं नास्ति तर्हि किमपि कार्यस्य शरणं गच्छामः, कार्यं कुर्मः सम्यक् रूपेण। तर्हि धनं प्राप्यते, धनेन भोजनं सङ्गृह्णामः। रोगः आगच्छति, वैद्यस्य शरणं गच्छामः। तर्हि पुनः जीवने एवमेव बहुविध दुःखानि आगच्छन्ति। बहुत सारे दुःख आते हैं। तर्हि तत्तत् दुःखस्य निवारणार्थम् एकैकस्य शरणं गच्छामः। किन्तु तथापि दुःखं भवति। जीवनमेव दुःखम् इत्येवं भवति। अथवा अज्ञानम् इत्येतत् दुःखं भवति। तर्हि कस्य शरणं गच्छामः? गुरुशरणं गच्छामः। अज्ञानम्, अज्ञानपीडा, अज्ञानसर्पस्य दशनं जातम् इति चिन्तयामः। तर्हि गुरु इति वैद्यस्य शरणं गत्वा अस्माकं ज्ञानं प्राप्य दुःखं निवारयामः इति अस्ति। तर्हि शरणम् इत्युक्ते तादृशम् अस्ति। शृणाति दुःखं, दुःख को नाश करता है इति शरणं। तर्हि शरणमपि कः अस्ति? परमरूपेण शरणं स एव अस्ति। दुःखनिवारकः कः अस्ति? मह्यं केनापि सह भवामि, साथ रहता हूँ तो मुझे मेरा दुःख नष्ट हो जाता, मम दुःखं नश्यति इति अस्ति। तर्हि वस्तुतः कश्चन व्यक्ति पार्श्वे अस्ति वा परमात्मैव पार्श्वे अस्ति वा इति चिन्तनीयम्। इत्युक्ते तत्रापि दुःखनिवारकः परमात्मा एव भवति। सः वृक्षेषु तस्य शक्तिं दत्वा दुःखं निवारयति। वृक्षों में शक्ति देकर निवारण करता है। वैद्येषु तस्य प्रवेशः, तस्य शक्तिः अस्ति। पुनः सर्वत्र तस्य शक्तिः प्रवहति। तर्हि तेनैव वयं दुःखं, अस्माकं दुःखं नश्यति। अतः तस्य नाम शरणं। हिस् नेम् इस् शरणं। तर्हि अनन्तरम् अग्रिमं नाम, नेक्स्ट् नेम् शर्मा इति विषये आसीत्। शर्मा इति क्षम्यतां शब्देपि क्षम्यतां वदतु। शरणं विषये अहं सम्यक् न जानामि, किन्तु अहं शरणम् इत्युक्ते आङ्ग्लभाषा शेल्टर् अहं बोधामि। शेल्टर् शेल्टर् इति अस्ति, सत्यं। यथा अहं शरणम् इत्युक्ते गृहम् इत्यपि अर्थः अस्ति। आम् आ, गृहमपि अस्ति। गृहं। एतत् पुष्पम् अपि अहं अपश्यं यत् जपो नास्ति। अहं न जानामि तत् पुष्पं किं नाम आसीत्, किन्तु जपो रक्तवर्ण अस्ति, तत् पुष्पं श्वेतवर्ण आसीत्। आम् आम्, अहं न जानामि। जपाकुसुमं रक्तवर्णं भवति। रेड् कलर्। अतः तत् जपो नास्ति, अहं न जानामि तत्। आम् आम् शरणमपि अहं शेल्टर् इति आम् आम्, चिन्तयामि। शेल्टर् इति। शेल्टर् किं आ, करोति? वाट् शेल्टर् डस् डु? तत्र शेल्टर् किं करोति? अस्माकं ऋतु ऋतु अनुगुणं वृष्टिकाले किञ्चित् दुःखं भवति। वासार्थं किमपि नास्ति, तद् दुःखं शृणाति, दुःखं नाशयति इति शेल्टर् इति शरणं। पुनः आतपे
आतपस्य दुःखं नाशयति इति शेल्टर् अपि शरणमस्ति इत्युक्ते दुःखनाशकत्वात् तस्य नाम शरणम् इति। हम्म? हम्म। तर्हि शरणम् इति शब्दस्य एवम् अर्थः अस्ति, दुःखनाशकः इति। तर्हि शृणाति दुःखम् अनेन इति शरणं। पुनः शर्म इति शब्दस्य अर्थः परमानंद रूपत्वात् शर्म, परम आनन्दरूपं। शर्म इति शब्दस्य अर्थः आनन्दः, मङ्गलम् इत्येवम् अर्थः अस्ति। तत्र मङ्गलम् आनन्दः इत्येतत् यत्किमपि अस्ति तत्सर्वं परमात्मैव इत्येवं वयं तत्र तस्यैव नाम इति वयं दृष्टवन्तः। कुत्र कुत्र मङ्गलम् अस्ति इति पश्यामः चेत् अस्माकं जीवने बहुत्र मङ्गलं वयं तत्र अनुभवामः, मङ्गलपदार्थान् अनुभवामः। तत्र सर्वत्र यः शक्तिः अस्ति एषः एव शक्तिः अस्ति इति। शर्मा इति विषये चर्चितमासीत्। अधुना अद्य विश्वरेताः हा केशव यतां शर्मा ईरान देशे शर्मा लज्जा समयः अस्ति। शर्म शर्म लज्जा शर्म लज्जा इति अस्ति, किन्तु शर्मा इति शब्दस्य व्युत्पत्तिः एवमस्ति, वयं दृष्टवन्तः। शब्दः शर्म इति लज्जा इति अस्ति, हिन्दी तत्र ईरान् देशे एवम् अस्ति। शर्म इति शब्दम् एकवारं पूर्वं दृष्टवन्तः, अहं पुनः पश्यामि। शर्मन् शर्मन् इति शब्दः अस्ति, पुल्लिङ्गस्य शब्दः शर्मन्, नपुंसकलिङ्गशब्दः। आनन्दः इत्यर्थः अस्ति शर्मन्, आनन्दः, मुदः, प्रीति, प्रमद, हर्ष, प्रमोद, आमोद, सम्मद, आनन्दतुः, आनंद, शर्मन्, शात, सुख, माद, मद, भोग, आमोद, हन्त, जोषम् इत्यपि एवम् अर्थाः सन्ति, समानार्थकपदानि सन्ति। अत्रापि श्रृ इति धातुः, अत्रापि श्रृ इति धातुः किमस्ति, सुखे, ब्रह्मणोपाधो एवम् इत्यादि अस्ति। शर्म तत्र शर्म भवतु इत्युक्ते मङ्गलं भवतु, सुखं भवतु इत्यर्थः अस्ति। शर्मन्, हैप्पी इत्येवम् अर्थः अस्ति। विष्णु शर्मन् इत्युक्ते तत्र विष्णु आनन्दवान् इति तत्र तस्यापि नाम अस्ति। पुनः शर्म इति विषये चर्चाकाले तत्र चत्वारि वर्णानि भवन्ति खलु, 4 वर्ण होते हैं ना, ब्राह्मण, वैश्य, क्षत्रिय, शूद्र इति चतुर्वर्णानां मध्ये शर्म इति नाम तत्र एतेषां भवति। कस्य भवति? शर्म इति नाम ब्राह्मणानां नामान्ते शर्म इति भवेत्, ब्राह्मणों के नाम के बाद शर्म होना चाहिए। क्षत्रियाणां नामान्ते वर्म इति भवेत्, वैश्याणां नामान्ते दत्त इति भवेत्, शूद्राणां नामान्ते दासः इति भवेत् इति तत्र एकः श्लोकः अस्ति। इत्युक्ते शर्मान्तं ब्राह्मणस्य स्थात् स्यात्, वर्मान्तं क्षत्रियस्य तु, धनान्तञ्चैव वैश्यस्य, धनान्तम् अन्त धन गोधनः एतद्धनः इति वैश्यस्य नाम भवेत्। स्यात् दासान्तं चान्त जन्मनः, अंत जन्मा को दासांत कहना चाहिए। एतद् विषये अपि किञ्चित् चर्चितं। पुनः चतुर्वर्णस्य विषये बहु किञ्चित् चर्चितम् आसीत्। अत्र किम् अस्ति, किम् उद्देश्यम् अस्ति चतुर्वर्णस्य, पुनः एतादृश नामदानस्यापि किं कारणमस्ति इत्यादि विषये अपि बहु चर्चितम् आसीत् पूर्वतनचर्चायां। तद्विषये पुनः विस्ताररूपेण चर्चां कुर्मः। शर्मा इति इत्युक्ते आनन्दः इति अस्ति तत्र। पुनः अधुना शर्मा इति नाम बहूनां भवति, बहुत सारे बहवः जनाः तेषां परम्परायां शर्मा इति नाम संस्थापितवन्तः अग्रे। तत् भवति, किन्तु शर्मवत् शर्म तेषाम् अन्तः वस्तुतः न भवति इत्यपि अस्ति। यथा केवलं नाम्ना शर्म अस्ति, नाम्ना ओन्ली इन् द नेम्, किन्तु वस्तुतः जीवनशैली अथवा जीवने शर्म अस्ति वा
इत्युक्ते आनन्दः किञ्चिदपि नास्ति इति दृश्यते, किन्तु सम्यक् करणीयं भवति। तत्र शर्म इत्युक्ते आनन्दः इत्येवम् अस्ति। तर्हि परमानन्दः एतत्तु सर्वेषां शर्म भवतु, सर्वेषां शर्म भवतु इत्येव उद्देश्यमस्ति, सभी के लिए शर्म हो एवं। तर्हि शर्म इति किमस्ति? मङ्गलम् इति, विष्णुः एव मङ्गलम् इति अस्ति। विष्णोः एव नाम, परमात्मनः परमशक्तेः नाम अस्ति शर्म, वही परमानन्दः इत्येव। अस्तु, अग्रिमं नाम विश्वरेताः इति नाम। एतस्य नाम्नः संख्या कथम् अस्ति? 88तमः नामः, 88th नेम्, विष्णु सहस्रनाम्नि 88th नेम् विश्वरेताः। एतस्य विषये किञ्चित्, विश्वस्य कारणत्वात् विश्वरेताः इति दृष्टम् आसीत्। रेतः, एतद्विषये अपि वयं चर्चितवन्तः, वि आल्सो डिस्कस्ड् अबौट् दिस्। रेतस् इति शब्दः, तत्र एकः शरीरस्य एकः धातुः अस्ति, अन्तिमः धातुः, लास्ट् धातु, येन उत्पत्तिः भवति। येन धातुना शरीरस्य, येन धातुना, इन् विच् धातु नेक्स्ट जनरेशन बिकम, तत्र अग्रिम जन्म भवति। यथा संतानोत्पत्ति कारणीभूत धातुः यः अस्ति रेतः इति उच्यते। तर्हि विश्वरेताः इति, रेतस् इति शब्दः, रेताः, रेतसी, रेतांसि इति तस्य एकवचन द्विवचन बहुवचन रूपम् इति चिन्तयामि। तद्विषये अपि चर्चितं, रेतस् इति। पुनः एकवारं स्मरणार्थं स्वीकरोमि। अत्र रेतस्, रेतः इति रीयते क्षरति इति, रीयते क्षरति इति अस्ति। तथा शुक्रं, शुक्रम् इति, शुक्रधातुः शरीरे यद्भवति। स्त्रीणां रजोमयं रेतो बीजाढ्यमिन्द्रियं नरे, रजोमयं रेतो बीजाढ्यम् इन्द्रियं नरे, तस्मात् संयोगतः पुत्रो जायते गर्भसम्भवः इति एकत्र अस्ति। कुत्र अस्ति? हारी, प्रथमे अहनि रेतश्च संयोगात् कलनञ्च यत् इति हारीते शरीरस्थाने प्रथमे अध्याये। हारीते इति, हारीतम् इति किमपि अस्ति ग्रन्थः, तत्र अस्ति स्त्रीणां रजोमयं रेतो, स्त्रियों का रजोमय, रजोगुण युक्तं रेतः, तत्र सृष्ट्यर्थं रजोगुणः भवेदेव। रजोमयं रेतः बीजाढ्यम् इन्द्रियं नरे, बीजाढ्य, बीजः तत्र नरेषु भवति इत्युक्ते पुरुषेषु भवति, नरे, इन्द्रियं नरे, तस्मात् संयोगतः पुत्रो जायते, तयोः द्वयोः संयोगतः पुत्रोत्पत्तिः भवति, गर्भसम्भवः, एतत् गर्भे सम्भवति इति अस्ति, अत्र अस्ति। तर्हि विश्वरेताः इत्युक्ते जन्मकारणम् अथवा विश्वहेतुः, विश्वकारणं यदस्ति, विश्वकारणम् इति भगवन्नाम, द नेम् आफ् भगवान्, विश्वरेताः। तर्हि एतदेव, किं प्रथमे अहनि रेतश्च संयोगात् कलनाच्च यत्, तस्मात् संयोगतः पुत्रो, प्रथमे अहनि, पहले दिन, कलनञ्च यत् इत्युक्ते कलनं नाम अहं न जानामि। पुनः माता पित्रोर्बीज दोषाद् शुभैश्चावृतात्मनः गर्भस्थस्य यदा दोषाः प्राप्य रेतो वहाः शिराः, शोषयन्त्याशु विपर्हन्यते, तत्र संपूर्ण सर्वांगः स भवत्यपुमान् पुमान् इत्युक्ते कथं भवति इति एवम् अस्ति। पुत्र अनन्तरं चरकसंहितायाम् अपि अस्ति, अप्सु रेतः पात निषेधो यथा, पानी में रेत को नहीं गिराना चाहिए एवं इत्यादि विषये वयं दृष्टवन्तः।
न वामहस्तेन उद्धृत्य पिबेद् वक्त्रेण वा जलम, वामहस्तेन जलम न पिबेत, वक्त्रेण वामहस्त में लेफ्ट हैंड से पानी को उठाकर पीना नहीं चाहिए, एवं अत्र अस्ति। पुनः नोत्तरेद अनुपस्पृश्य न उत्तरेद अनुपस्पृश्य नाप्सु रेतस समुत्सृजेत, पानियों में रेतस को बहा नहीं देना चाहिए इत्युक्ते वेस्ट न कर्तव्यम् इत्येवम् अस्ति इति कौर्म उपविभागे कौर्मपुराणे एवम् अस्ति इति। पारदम् इत्यपि अस्ति, रेतः इत्युक्ते एतत् मर्क्युरी इत्यपि अर्थः अस्ति। एवं बहुविधा अर्थाः सन्ति। वृष्टिं लक्षणानाम् अपां देवानां, वृष्टिं लक्षणानाम् अपां देवानां रेतस्त्वाद्रेत उच्यते। देवानां रेतो वर्षमिति, देवताओं का जो रेत है रेतस इति यदस्ति, देवतानां वर्षम वृष्टिः इति अस्ति। वृष्टि से ही सब कुछ वो देवताएं बढ़ाते हैं, सर्वं वर्धयन्ति इति। वृष्टिः देवतानां रेतः, देवताओं के रेतस है। यथा मनुष्याणां रेतः इति धातुः यदस्ति तेन पुत्रोत्पत्तिः भवति, तथैव देवतानां रेतः भवति, तेषां कार्याणि एतानि इति। सृष्ट्यां विद्यमानानि, पृथिव्यां विविधानि कार्याणि, वायुः, वृष्टिः इत्यादि भवति खलु। अथवा वृष्टिना यत्किमपि अस्ति, पञ्च इन्द्रियाणि तत्र सम्यक् कार्यं कुर्वन्ति एतेन वृष्टिः इत्येवं स्वीकृतम्। एवमेव बहुत्र यत् आसीत् तत्सर्वं वयं दृष्टवन्तः। विश्वरेताः इति शब्दस्य अर्थः, तत्र रेतस् इति शब्दस्य स्ट्रीम् इत्यपि अर्थः अस्ति। करेण्ट्, स्ट्रीम्, फ्लो, रेन् आर् वाटर् इत्यपि अर्थः अस्ति। फ्लो इत्यपि अर्थः अस्ति। पुनः फ्लो आफ् सीमन् इत्यपि अर्थः अस्ति। सेमिनल् फ्लूइड्, स्पर्म्, सीड् इत्यादि अर्थाः रेतस् इति विषये सन्ति। विश्वरेताः इति शब्दस्य अर्थः एवमासीत् इति दृष्टमासीत् वयं दृष्टं। पुनः प्रजाभवः इति अग्रिमं नाम। प्रजाभवः इति नाम विषये किमस्ति? सर्वाः प्रजाः यत् सकाशाद् उद्भवन्ति स प्रजाभवः। सर्वाः प्रजाः इति शब्दस्य अपि अर्थः प्रजायन्ते इति। प्रजाः, द वन हू बिकम तत्र बॉर्न, प्रजा प्रकृष्टेन जायन्ते इति प्रजाः। यत्किमपि प्रजायते सर्वेषां तत्र प्रजाः इति बहुवचने स्वीकृतमस्ति। बहुवचने प्रजाः शब्द का अर्थ जो भी प्रजात होते हैं, उत्पन्न होते हैं, वो सारे प्रजाः। तर्हि प्रजायन्ते अनेन यत् सकाशाद् उद्भवन्ति, जहाँ से, जिस स्थान से उत्पन्न होते हैं, यत् सकाशाद् उद्भवन्ति इति प्रजाः। उत्पत्तिः कस्मात् भवति इति एतद्विषयेपि चर्चितम् आसीत्। उत्पत्तिः भवति वा कस्यापि, यथा पृथिवी इति अस्ति, एतत्तु पूर्वमपि आसीत्, पहले भी था। तस्य रूपं स्वरूपं भिन्नमस्ति, तस्य स्वरूपं भिन्नमस्ति, तस्यापि उत्पत्तिः अस्ति वा इति प्रश्नः। पृथिवी, आकाशः तु पूर्वम् आसीत्, अधुना किञ्चित् गृहम् अन्यथा निर्मितं, तर्हि गृहाकाशः किञ्चित् भिन्नं, गृहे विद्यमानः आकाशः किञ्चित् भिन्नं दृश्यते, किन्तु पूर्वमपि आसीत्। तेजः इति, अग्निः इति पश्यामः चेत् अग्निः अपि पूर्वम् आसीत्, तस्य रूपं स्वरूपं भिन्नमस्ति। तत्र पृथिवी तेजो वायुः, तस्यापि रूपं भिन्नम् आसीत्, अधुना भिन्नमस्ति। इत्युक्ते पूर्वं सर्वम् आसीत् खलु। इत्युक्ते केन रूपेण आसीत्, किस रूप में था। एवमेव पश्यामः चेत् पूर्वम् आसीत् केनापि अन्यद् रूपेण आसीत्, ततः पूर्वम् अन्यद् रूपेण आसीत्, एवमेव अनन्तकालपर्यन्तम् अन्यद् रूपेण एव आसीत् इति एवं चिन्तनं भवेत्। किन्तु
आकाशस्य ज्ञानं केन रूपेण अस्ति इत्यादि विषये वयं चर्चितवन्तः। आकाश का ज्ञान किस रूप में है? तत्र वायोः ज्ञानम् अस्ति खलु। वायोः ज्ञानं, वायु का ज्ञान कब से है, कदा आरभ्य अस्ति, कथं तद् उत्पन्नं, वायोः ज्ञानं कथम् उत्पन्नम् इत्यादि वयं तत्र चर्चितवन्तः। श्रूयते वा ध्वनिः? सम्यक् श्रूयते खलु? श्रूयते वा ध्वनिः? इदानीं श्रूयते हा। मध्ये। तदेव ज्ञानं, ज्ञानम् इति अपि उत्पद्यते खलु। ज्ञानम् अधुना बाल्यादारभ्य किमपि पूर्वम् आकाश, वायु, शब्द, स्पर्श, रूप, रसगन्ध किमपि नासीत्। तर्हि एकं तत्र दूरवाणी आगच्छति, अहं सन्देशं प्रेषयामि, सन्देशं सम्प्रेष्य वदामि। अतः न श्रूयते। अस्तु, किमस्ति? तदेव वायुज्ञानम्, आकाशज्ञानं, तत्सर्वम् एकस्मादेव आगच्छति खलु। एक ही जगह से सभी का ज्ञान हो रहा है। सर्वेषां ज्ञानम् अन्येन अन्येन भवति वा, अन्य अन्य लोगों से हो रहा है क्या? एकेन एव भवति खलु। तत्र एकस्मिन् कश्चन शक्तिः अस्ति सर्वदर्शनार्थं। सब कुछ देखने का शक्ति एक ही में है, एकस्मिन्नेव सर्वदर्शनशक्तिः अस्ति। तर्हि एतत् सर्वं कुतः आगच्छति? तत्र यः परमशक्तिः अस्ति तेनैव एतत् सर्वं अस्ति इति। तत्र प्रजाभवः, प्रजानां, प्रजाः एतत् सकाशात् उद्भवन्ति। जो भी प्रजा है, प्रजात वस्तु है, वो सब कुछ यहाँ से उत्पन्न होते हैं। इसीलिए वो प्रजाभवः इति नाम सार्थकं अस्ति विष्णोः। पुनः अहः इति तत्र उक्तम्। अहः इति शब्दस्य अर्थः दिनम् इति, डे इत्यर्थः अस्ति। डे इत्यपि तस्य नाम, हिस् नेम् इस् डे। अहः दिनं, 90तमः नामः, 19th नेम्, अहः दिनं। तर्हि प्रकाशकत्वात्, प्रकाशरूपत्वात् अहः, प्रकाश स्वरूप के कारण अहः दिनम् इति अर्थः अस्ति। तर्हि प्रकाशः इत्युक्ते किमस्ति इति पश्यामः चेत्, प्रकाशः ज्ञानम् इति अर्थे वयं दृष्टवन्तः। तर्हि एतद्विषये इतोपि सम्यक् रूपेण चर्चितव्यम् अस्ति। समयः अपि जायमानः अस्ति, विलम्बेन आरम्भः जातः, किन्तु भवन्तः वदन्तु, अहः प्रकाशम् इति किमर्थम् उच्यते? अहः इत्युक्ते दिनम् इति अर्थः। दिनम् अपि स एव, आल्सो ही इस् डे इति, नैट् नास्ति, डे इति अस्ति, दिनम्। अहः एतत् प्रकाशः अस्ति इति। किमर्थं सः प्रकाशः इति उच्यते? अहं बाल्ये यथा कोटिसूर्यसमप्रभः इति गणपतिस्तुतिः मध्ये आसीत्, कोटिसूर्यसमप्रभः। तर्हि कोटिसूर्यसमप्रभः इत्युक्ते कथं भवति? कोटिसूर्यसमानप्रभा कैसा होता है? अहं चिन्तयामि स्म, यथा एकः सूर्यः अस्ति, सूर्य है, उसको कॉपी करके दो सूर्य करना है, कॉपी पेस्ट टू सूर्य, एवमेव चत्वारि सूर्याः, एवमेव कोटिसूर्यः पुरतः आगच्छन्ति चेत् कथम् इति, एवं कल्पनां करोमि स्म। इत्युक्ते तत्र तत्र आशयः एवम् अस्ति। प्रभा इति शब्दस्य कः अर्थः? प्रभा, प्रकाशः। प्रकाश इति शब्दस्य अर्थः अस्ति प्रकाशः, काशते। काशते इत्युक्ते दिखाई देता है, द वन हू तत्र शोस्, प्रकाशः। प्रकाशते इत्युक्ते द वन थिंग दैट शोस् एवरीथिंग, सर्वं काशते इति प्रकाशः, प्रकाशयति इति।
अथवा दृश्यते इति, काशते दृश्य किमस्ति प्रकाशशब्दस्य, तर्हि प्रकाशः, तर्हि अन्धकारः अपि काशते वा न वा? अन्धकारस्य अन्धकारः काशते, तर्हि दृश्यते, तदपि तत्रापि प्रकाशः अस्ति। अथवा दुःखं काशते, दुःखं दृश्यते, तर्हि तत्रापि कश्चन प्रकाशः अस्ति। प्रकाशं विना सुखानुभवः अपि नास्ति, दुःखानुभवः अपि नास्ति। तत्र अनुभवः इति, तस्य दर्शनम् अपि भवितुं कश्चन ज्ञानं, प्रकाशः अपेक्षते। एवमेव सुखं वा भवतु, दुःखं वा भवतु, ज्ञानं वा भवतु, अज्ञानं वा भवतु, अज्ञानस्य दर्शनार्थमपि कश्चन प्रकाशः, अज्ञानम् अस्ति इति कथं ज्ञायते? तदपि प्रकाश्यते खलु, प्रकाशितः भवति। अज्ञानं प्रकाशितः इत्युक्ते अज्ञानस्य अस्तित्वं दृश्यते इति चिन्तयामः चेत् अज्ञानस्य प्रकाशः भवति इत्युक्ते अज्ञाने अपि प्रकाशः अस्ति, अंधकारे अपि प्रकाशः इत्युक्ते अंधकारमपि दृश्यते खलु, आल्सो वि सी डार्कनेस इत्युक्ते तदपि कथं प्रकाशते इत्युक्ते अन्तः तत्र किमपि एकः शक्तिः अस्ति, परमात्मशक्तिः सर्वत्र यः प्रवहति सः शक्तिः प्रकाशयति, तदेव प्रकाशः। अधुना दिनम् अस्ति वा रात्रिः अस्ति वा? अधुना भवन्तः रात्रौ शयनं कुर्वन्ति, शयनकाले तत् सः तत् शक्तिः, परमात्मशक्तिः अस्ति, अहं शयनं करोमि इति अनुभवः नास्ति चेदपि शयने कश्चन अनुभव तो अस्ति, शयन में भी कोई ना कोई अनुभव है। प्रातः उत्थाय वयं स्मरणं कुर्मः, तस्य प्रातः सुबह उठकर उसका स्मरण करते हैं, तर्हि शयनं रात्रौ कुर्मः इत्यपि यद्यपि अस्ति, तत्रापि कश्चन अनुभवः अस्ति, तत्रापि कश्चन प्रकाशः अस्ति इति अस्ति। तर्हि तर्हि दिनम् इति तस्मै उच्यते। दिनम् इत्युक्ते अधुना अहं पश्यन् अस्मि, जीवनम् अस्ति, मम जीवनम् अस्ति, सर्वं चलति खलु, प्रचलति, सृष्टिः प्रचलति, कथं दिनम् अस्ति, एतत् सर्वं परमात्मना प्रकाशेण दिवा अस्ति अत्र, अतः सृष्टिः प्रचलति। यदि परमात्म प्रकाशः नास्ति तर्हि रात्रिः भवति इति, इत्युक्ते किमपि न चलति, निरन्तरं सृष्टिः चलति खलु, निरन्तरं पृथिवी भ्रमति। वयं तु शयनं कुर्मः, सूर्यः अस्तङ्गतः भवति यद्यपि, तथापि पृथिवी तु चलति खलु, भ्रमणं करोति, तदपि एकस्य शक्तिना भ्रमणं करोति, एक शक्ति से भ्रमण करता, तदपि दिनम् इत्येव तस्य वक्तुं शक्यते। अस्माकं दिनम् एतद् अल्पमस्ति, एतदपि स एव अस्ति। अभी जो सुबह होता है, प्रातः कालादारभ्य रात्रि पर्यन्तं यद् दिनमस्ति सर्वं दृश्यते, सर्वाणि कार्याणि यदा प्रचलन्ति, जब सभी कार्य प्रचलित होते हैं, दिनम् इति अस्ति सर्वं, तदपि परमात्मा एव तत्र स्वयं सर्वं प्रकाशयति इत्येव अस्ति। यथा सूर्यस्य विषये उच्यते, अन्तः सूर्यः कश्चन अस्ति, अंदर कोई एक सूर्य है, तस्यैव प्रतीकः बहिः अपि सूर्यः अस्ति। तस्यैव प्रतीकः इत्युक्ते प्रतीकशब्दस्य आङ्ग्लभाषायां कः अर्थः? मॉडल ऑफ इनर सूर्य इज आउटर सूर्य। एवं अन्तः सूर्यस्य प्रतीकः बहिः सूर्यः अस्ति इति उच्यते। तर्हि प्रतीकः इत्युक्ते तत्सदृशः इत्येव अर्थः अस्ति। वैसे ही बाहर भी सूर्य है, बहिः सूर्यः सर्वं यथा प्रकाशति यति, तथैव अन्तः सूर्यः सर्वमपि यत्किमपि अस्ति तत्सर्वं प्रकाशयति। तत् दिनम् इति तदर्थं तस्य नाम अस्ति। सः यत्र यत्र गच्छति तत्र तत्र दिनमेव भवति,
वहाँ वहाँ दिन ही होता है। यथा सूर्यः यत्र यत्र गच्छति तत्र तत्र दिनमेव रात्रिं निवारयति। दिनम स्वयमेव दिनम भूत्वा आगच्छति, खुद ही दिन बनकर आता है। सूर्यः आगच्छति दिवाम दिवसम आनयति, दिन को लाता है। अहः आनयति, सुबह को लाता है। एवमपि अस्ति, सूर्यः सुबह प्रातः इति यदस्ति भिन्नं नास्ति। तत्तु मिलित्वा इव भवति खलु सर्वदा, शब्द अर्थवत्। शब्द और अर्थों जैसा साथ ही रहता है, तथैव सूर्यः दिनं मिलित्वा इव भवति। अतः अहः इति तस्य नाम अस्ति। इतोपि चर्चाम् अग्रे कुर्मः। अत्र समाप्तिः भवतु अद्य। अग्रे अनुवर्तयामः अहः इति विषये। भवतां चिन्तनं किमपि अस्ति वा वक्तव्यम्? अस्ति चेत् उच्यन्ताम्। नास्ति वा? नास्ति। मम नास्ति। अहं केवलं उदयनः महोदय अहं चिन्तयामि यत् सः रात्रौ दीर्घकालः जागरितः आसीत्, प्रायशः इदानीं सः शयने स्वप्नः अस्ति। सः अहं न जानामि सः अवदत् यत् अहम् आगमिष्यामि, किन्तु अहम् इदानीं पश्यामि यत् सः न आगच्छत्। धन्यवादः। अस्तु अस्तु। अधुना अहं समापयामि। पुनः श्वः मिलामः। श्वः मिलामः। मम कार्यं भवति चेत् सूचयामि। यथाशक्ति सार्धसप्तवादनात् पूर्वम् आरम्भं कर्तुं प्रयासं करोमि। यदि प्रातः शीघ्रं मम दिवा भवति इत्युक्ते अज्ञानात् तत्र बहिः गच्छामि, तर्हि शीघ्रं यदि उत्थानं भवति, 4:30 उत्थानं कर्तव्यम् इति अस्ति। अट्लीस्ट् न्यूनातिन्यूनं 5 वा उत्थानस्य अभ्यासः करणीयः। अहं तु 4:30 परम् उत्तिष्ठामि। अतः कार्याणि विलम्बेन भवन्ति। इतोपि तत्र भवति चेत् इतोपि शीघ्रं सम्यक् रूपेण 7 आरम्भं कर्तुं शक्नोमि। 7 बजे प्रारंभ कर सकता हूँ। अस्तु, अधुना समापयामि। पुनर्मिलामः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः।